ओम हिरण्यवर्णाम हरणीम सुवर्ण रजतश्वजाम चंद्राम हिरण्मयीम लक्ष्मीम जातवेदो मावह ताम ममावह जातवेदो लक्ष्मीर्मनपगामिनीम यस्याम हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वामृतमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मादेवीद्युषदां कां सोऽस्मितां हिरण्यप्राकारामाग्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदाराम् तान् पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णो तपसो द्विजातो वनस्पतिस्तव वृक्षोत भिल्वः तस्य फलानि तपसानुधन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुध मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीषिणीं ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य महिश्रीष्वयुतां व्यसः कर्धमेन प्रजावूता मयि संभवकर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्पृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वते श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्नमः सर्वदा वरांकुशौपासमबीतिमुद्रां करैर्वहन्तीं कमलासनस्तां भालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते ॐ महाधे महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीर्वक्षस्यमायुष्यमारोऽघ्यमाविदाच्चोवमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः
ओम मेदा देवी जुषमाना नागा आदिस्वाची भद्रा सुमनस्यमाना त्वया जुष्टा नुदमाना दुरुक्ता आन बृहद्वदेम वितते सुवीरा आ त्वया जुष्टा वृषिद्भवति देवि त्वया ब्रह्मा गतश्रीर्तत्वया आ त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषश्वद्रविनो न मेदे मेधाम् इन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना उबावा दत्ताम् पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामा आम् मेधासुरभिर्जशताग स्वाहा आमा आम् मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामा आम् मेधा सुप्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयिघ्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्योभ्राजो ददातु नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नेताः प्रणतां स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चैन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां बुद्ध्यै सिद्ध्यै कूर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्याप्त्यै तवैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नटास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्ये विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भूतानां चाखिलेषु या भूतेषु सततं तस्मै व्याप्यै देव्यै नमो नमः। चितिरूपेण या कृत्स्नम् एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सूर्यै पूर्वमभीष्टसंश्रया यता सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्याभिहन्तु चापदः। तदनन्तरं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं आचमनीयं समर्पयामि।
धरणी धरणी धारिणी धेनुर्धरित्री धावनी धवा कृष्णाम्भरं प्रयच्छामि विद्युत अंगजटादरे ओम श्री वाराही देव्यै नमः। ओम श्री वाराही देव्यै नमः। वस्त्रं समर्पयामि। Halloween.